श्रीगुरुभ्यो नमः। हरिः ॐ। नमः सहमानाय निर्व्याधिने, नमः सहमानाय निर्व्याधिने, नमः सहमानाय निर्व्याधिने, आव्याधिनीनां पतये नमः, आव्याधिनीनां पतये नमः, आव्याधिनीनां पतये नमः। नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमः, नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमः, नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमः। नमः ककुभाय निषङ्गिणे, नमः ककुभाय निषङ्गिणे, नमः ककुभाय निषङ्गिणे, स्तेनानां पतये नमः, स्तेनानां पतये नमः, स्तेनानां पतये नमः। नमः ककुभाय निषङ्गिणे, स्तेनानां पतये नमः, नमः ककुभाय निषङ्गिणे, स्तेनानां पतये नमः, नमः ककुभाय निषङ्गिणे, स्तेनानां पतये नमः। नमो निषङ्गिण इषुधिमते, नमो निषङ्गिण इषुधिमते, नमो निषङ्गिण इषुधिमते, तस्कराणां पतये नमः, तस्कराणां पतये नमः, तस्कराणां पतये नमः। नमो निषङ्गिण इषुधिमते, तस्कराणां पतये नमः, नमो निषङ्गिण इषुधिमते, तस्कराणां पतये नमः, नमो निषङ्गिण इषुधिमते, तस्कराणां पतये नमः। नमो वञ्चते परिवञ्चते, नमो वञ्चते परिवञ्चते, नमो वञ्चते परिवञ्चते, स्थायूनां पतये नमः, स्थायूनां पतये नमः, स्थायूनां पतये नमः। नमो वञ्चते परिवञ्चते, स्थायूनां पतये नमः, नमो वञ्चते परिवञ्चते, स्थायूनां पतये नमः, नमो वञ्चते परिवञ्चते, स्थायूनां पतये नमः। नमो निचेरवे परिचराय, नमो निचेरवे परिचराय, नमो निचेरवे परिचराय, अरण्यानां पतये नमः, अरण्यानां पतये नमः, अरण्यानां पतये नमः। नमो निचेरवे परिचरायारण्यानां पतये नमः, नमो निचेरवे परिचरायारण्यानां पतये नमः, नमो निचेरवे परिचरायारण्यानां पतये नमः। नमस्रुकाविभ्यो जिघागुं सद्भ्यः, नमस्रुकाविभ्यो जिघागुं सद्भ्यः, नमस्रुकाविभ्यो जिघागुं सद्भ्यः, मुष्णतां पतये नमः, मुष्णतां पतये नमः, मुष्णतां पतये नमः। नमस्रुकाविभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमः, नमस्रुकाविभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमः, नमस्रुकाविभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमः। नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः, नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः, नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः, प्रकृन्तानां पतये नमः, प्रकृन्तानां पतये नमः,
प्रकृन्तानां पतये नमः नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमः नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमः नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमः नम उष्णीषिणे गिरिचराय नम उष्णीषिणे गिरिचराय नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमः कुलुञ्चानां पतये नमः कुलुञ्चानां पतये नमः नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमः नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमः नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमः नम इषुमद्भ्यः नम इषुमद्भ्यः नम इषुमद्भ्यः धन्वाविभ्यश्च वो नमः धन्वाविभ्यश्च वो नमः धन्वाविभ्यश्च वो नमः नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमः नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमः नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमः नम आतन्वानेभ्यः नम आतन्वानेभ्यः नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः प्रतिदधानेभ्यश्च वो नमः प्रतिदधानेभ्यश्च वो नमः नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः नम आयच्छद्भ्यः नम आयच्छद्भ्यः नम आयच्छद्भ्यः विसृजद्भ्यश्च वो नमः विसृजद्भ्यश्च वो नमः विसृजद्भ्यश्च वो नमः नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमः नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमः नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमः नमोऽस्यद्भ्यः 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 विद्यद्भ्यश्च वो नमः विद्यद्भ्यश्च वो नमः विद्यद्भ्यश्च वो नमः नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमः नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमः नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमः नम आसीनेभ्यः नम आसीनेभ्यः नम आसीनेभ्यः शयानेभ्यश्च वो नमः शयानेभ्यश्च वो नमः शयानेभ्यश्च वो नमः नम आसीनेभ्यः शयानेभ्यश्च वो नमः नम आसीनेभ्यः शयानेभ्यश्च वो नमः नम आसीनेभ्यः शयानेभ्यश्च वो नमः नमस्वपद्भ्यः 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 जाग्रद्भ्यश्च वो नमः जाग्रद्भ्यश्च वो नमः जाग्रद्भ्यश्च वो नमः नमस्वपद्भ्यो जाग्रद्भ्यश्च वो नमः नमस्वपद्भ्यो जाग्रद्भ्यश्च वो नमः नमस्वपद्भ्यो जाग्रद्भ्यश्च वो नमः नमस्तिष्ठद्भ्यः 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 धावद्भ्यश्च वो नमः धावद्भ्यश्च वो नमः धावद्भ्यश्च वो नमः नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः
नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः नमः सभाभ्यः नमः सभाभ्यः सभापतिभ्यश्च वो नमः सभापतिभ्यश्च वो नमः सभापतिभ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमः नमो अश्वेभ्यः नमो अश्वेभ्यः नमो अश्वेभ्यः अश्वपतिभ्यश्च वो नमः अश्वपतिभ्यश्च वो नमः अश्वपतिभ्यश्च वो नमः नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः।